द्वादश ज्योतिर्लिंग स्त्रोत्र लघु स्त्रोत्र सौराष्ट्रे सोमनाद श्रीशैले मल्लिकार्जुन उज्जैन महाकाल ओंकार मलेश्वर पल्यावैद्यनाथञ्च ढाकिन्यान् भीमशङ्करम् तु तु रामेशं नागेशं दारुपावने वारणाश्चातु विघ्नेशं त्रयम्बकं गौतमीतटे तु केदारम् गृष्णे शन्तु विशालके एतानि ज्योतिर्लिङ्गानि सायं प्रातः पटे नरा सप्तजन्मकृतं पापं स्मरणेन विनश्यति सम्पूर्णस्तोत्रम् सौराष्ट्रदेशे विशदे तिरं मे ज्योतिर्मयं चन्द्रकलावतंसं भक्तप्रदानाय कृपावतीर्णं तं सोमनाथं शरणं प्रपद्ये श्रीशैलशृङ्गे विविधप्रसङ्गे शेषादिशृङ्गेऽपि सदा वसन्तम् तमर्जुनं मल्लिकपूर्वमेनं नमामि संसारसमुद्रसेतुम् अवन्तिकाया विहितावतारम् मुक्तिप्रदानाय च सञ्जनाना अकालमृत्योर्परिरक्षणार्थं वन्दे महाकालमहासुरेशम् कावेरिका पवित्रे समागमे सज्जनतारणाय सदैव मान्धातृपुरे वसन्तम् ओङ्कारमीशं शिवमेकमीडे पूर्वोत्तरे प्रज्वलिका निदाने सदा वसन्तं गिरिजासमेतं सुरासुराराधितपादपद्मं श्रीवैद्यनाथं तमहं नमामि यङ्गाकिनीशाकिनीकामसाज निश्चेव्यमाणं पिशिताशशनिशं सदैव भीमादिप्रदप्रसिद्धं तं शङ्करं भक्तहितं नमामि जलराशियोगे। निबद्धसेतुं विशिखैरसङ्ख्ये श्रीरामचन्द्रेण समर्पितं तं रामेश्वराख्यं नियतं नमामि यां मे सदङ्गे नगरे तिरं मे विभूषितां विविधश्च भोगे सम्भक्तिमुक् प्रदमिं च मेक श्रीनागनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हतपा वाराणसीनाथमनाथनाथ श्रीविश्वनाथं शरणं प्रपद्ये सह्यादृशीर्षे विमले वसन्तं गोदावरीतीर्थपवित्रदेशे यद्दर्शनात् पातकं पाशुनाशं प्रयाति ततं शम्बके मीशमीणे महाद्रीपार्श्वे तटेरमन्तसम्पूजनां सततं मुनिन्द्रे सुरासुरैक्षयक्षमहारोगगाजे केदारमीशं शिवमेकमीडे इलापुरे रम्य विशालकेऽस्मिन् समुल्लसन्तञ्च जगद्वेरण्यम् वन्दे महोदारतरस्वभावं गृष्णेश्वराख्यं शरणं प्रपद्ये ज्योतिर्मयद्वाशकलिङ्गानां शिवात्मनां प्रोक्तमिदं क्रमेण स्तोत्रं पठित्वा मनुज्योतिभिक्त्या फलं तदालोक्य निजं भजे च इति श्री द्वादशज्योतिर्लिङ्गस्तोत्रं सम्पूर्णं स्वामी समर्थम्